नमो नारायणाय पितृभ्यो नमः रुचिरुवाच अरचितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पित्रेणसुदधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रींश्च सर्वलोका नमस्कृतान् अक्षय्यस्य सदा दात्रीं नमस्येऽहं कृतञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु शप्तुषु शु। स्वयं नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामीस्तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान्नमस्यामि पितॄनहाम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यत नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः पितृभ्यो नमः